तदा शिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृति पुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शङ्करं लोकशङ्करम्। अपारि करुणा सिन्धुं ज्ञानदं शान्तरूपिणं श्रीचन्द्रशेखर गुरुं प्रणमामि मुदान्वहम्। சுபாஷினி ஆரம்பிச்சிருமோ? பிரார்த்தனா ஸ்லோகால இருந்து தானே பட படிக்கணும். முடிய வெளியே ஒரு 2 ஸ்லோகம் படிச்சா போறோம். गजानन पद्मार्कं गजाननम् अगणितम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्रीरामचंद्र स्वामिने नमः। श्रीरामोदन्दं बालकाण्डः श्रीपतिं प्रणिपत्याहं श्रीवत्साङ्कितवक्षसं श्रीरामोदन्दमाख्यासे श्रीवाल्मीकिप्रकीर्तितं। पुरा विश्ववसः पुत्रो रावणो नाम राक्षसः आसीदस्यानुजो शास्त्रं कुम्भकर्णविभीषणौ हेतुतीव्रेण तपसा प्रत्यकृत्य वेतसं वव्रिरे च वरानिष्टाम् अस्मात् आश्रितवत्सलात् रावणो मानुषैर्धन्यैः अवत्यत्वं तदानुजः नित्येवत्वेच्छया निद्रां कुम्भकर्णो अवृणीत च विभीषणो विष्णुपत्नीं वव्रे सत्त्वगुणान्वितः तेऽप्ययेतान् वरान् दत्त्वा तत्रैवान्तर्दधे प्रभुः। रावणस्तु ततो गत्वा रणे जित्वा धनाधिपं लङ्कापुरीं पुष्पकं च कृत्वा तत्र वसत्सुखं। यादुदानास्ततः सर्वे प्रसादलनिवासिनः दशाननं समाश्रित्य लङ्कां च सुखमावचन्। मन्दोदरीमयसुतां परिनीय दशाननः तस्यात् उत्पादयामास मेघनादाह्वयं सुतं। रसां रसतलं चैव विजित्य स तु रावणः लोकान् आक्रमयन् सर्वान् जहार स विलासिनीः। दूषयन् वैदिकं कर्म द्विजान् अर्थयति स्म सः आत्मजेनो ततो युद्धे वासवं चाप्यपीडयत्। तदीयतरुरत्नानि पुनरानाय किङ्करैः स्थापयित्वा तु लङ्कायाम् अवसच्चिराय सः ततस्तस्मिन् अवचरे विधातारं दिवोकसः उपगम्यो चिरे सर्वं रावणस्य विशेषितम्। तदा कर्णय सुरैः प्राप्य दुग्धोदधेष्टदम्
जोदतेष्टदम् तुष्टावच कृषिकेशं विधाता विविधैः स्तवैः आविर्भूत्या दैत्यारिः प्रपंच च पितामहम् किमर्थम् आगतो अस्ति त्वं साकं देवगणैरिति ततो दर्शनात् पीठम् अजस्तस्मै न्यवेदयत् तच्छ्रुत्वोवाच सादारं हर्षयन् विष्टरश्रवाः अलम्बयेनात्मयोने गच्छ देवगणैः सह अहं दाशरथी भूत्वा अनिष्यामि दशाननम् आत्मांश्चैत्य पुरा सर्वे भूमौ वानररूपिणः जायेरन्मम साहाय्यं कर्तुं रावणनिग्रहे एवमुक्त्वा विधातारं तत्रैवान्तर्दधे प्रभुः बद्मयोनिस्तु गीर्वाणैः समं प्रायात् प्रहिष्टदिः अजीजन ततः चक्रे बालिनं नाम वानरं सुग्रीवम् अभिमार्ताण्डो हनुमन्तं च मारुतः पुरैव जनयामास जाम्बवन्तं च पद्मजः एवमन्ये च विबुधाः कबीन जनयन् बहून् तदो वानरसङ्कानां वाली परिवृतोऽभवत् अखिलैश्चाकं किष्किन्धामद्युवास च आसीत् दशरथो नाम सूर्यवंशे अधपार्थिवः भार्यापुत्रोऽपि लब्धवासौ तासुलेभेन सन्ततिं ततः सुमन्त्रवचनात् लक्ष्य शृङ्गं च भूपतिः आनीय पुत्रकामेष्टिम् आरेभे स प्रोहितः अदा अग्निरुदितः कक्षित् गृहीत्वा पायसं चरुम् एतत् प्राशाय पत्नीस्त्वम् इत्युवाच इदान् नृपायसः तद्गृहीत्वा तदैवासो पत्नी प्राशय उत्सुकः साक्षात् प्रशान्तिवा निर्वात् अधारयन् पूर्णे काले अदे कौसल्या सज्जना भोजभास्करम् अजीजनत् रामचन्द्रं कैकेयी भरतं तदो लक्ष्मण शत्रुघ्नौ सुमित्र अजीजनत् सुतौ अकारयत् पिता तेषां जातकर्मादिकं द्विजे तदो वव्रितिरे अन्योन्यं स्निग्धाश्च चत्वार एव ते चत्वार एव ते सकलासु स विद्यासु नैपुण्यम् अभिलेभिरे कदा कदाचिदागत्ये
विश्वामित्रो महामुनिः ययाचे यज्ञरक्षार्थं रामं शक्तितरोपमम् वसिष्ठवचनात् रामं लक्ष्मणेन समन्वितं कृच्छेन नृपतिस्तस्य कौशिकस्य करे ततो हौ गृहीत्वा तदो गच्छन् बलामधिबलां तदा अस्त्राणि च समग्राणि ताप्याम् उपदिदेशसः ताप्याम् उपदिदेशसः गच्छन् जहानुजो रामः कौशिकेन प्रचोदितः ताडकामवधीद्वान् लोकपीड अवधीत धीमान् ताडकाम् अवधीत धीमान् लोकपीडन तत्परां तदः सिद्धाश्रिताश्रमं प्राप्य कौशिकः सह राघवः अत्वरं च समारेभे राक्षसाश्च समागमन् राघवस्तु तदो अस्त्वेन सित्वा मारीचमर्णवे सुबाहु प्रमुखान् हत्वा यज्ञं च पालयन् मुनेः कौशिकेन तदो रामो नीयमानः सहानुजः अकल्याश्चापनिर्मोक्षं कृत्वा चाप्य सम्प्राप्य जनकेनार्चितो रामः कौशिकेन प्रचोदितः सीतानिमित्तमानितं पपञ्च धनुरेश्वरं तदो दशरथं दुदैः आनाय्य मिथिलाधिपः रामादित्यस्तदस्तेभ्यः सीतात्याः कन्यका तदो गुरुनियोगेन कृतो उत्वाहः सहानुजः राघवो निर्ययो तेन जनकेनारुमानितः तदा जनकेनोरुमानितः तदा कर्णय धनुर्बङ्खम् आयान्तं रोषभीषणं विचित्य भार्गवं रामम् अयोध्यां प्राप राघवः ततः सर्वजनानन्तं कुर्वाण चेष्टितैः स्वहैः ताप्याम् अत्युवाच काकुत्स्थः सीतया सहितः सुखम् इति श्रीरामो गन्धे बालकाण्डः समाप्तः। सुभाषिनी
இருக்கானே நான் ரீட் பண்ணிடவா? 10 நானே ரீட் பண்ணிட்டுமா, அப்புறம் நீங்க பண்ணுங்க. இருக்கான்னு தெரியல. சரிங்க. அயோத்தியா காண்டஹ கேக்குறதா? இப்ப கேக்குறதா? ஏதஸ்மின் அனந்தரே கேகம் மாதுலஸ்ய யுதாஜிதக பிரயயோ பரதக ப்ரீதக சத்ருக்னேன சமன்விதக தத பிரகிருதிபிஹ சாஹம் மந்த்ரயித்வா ச பூபதிஹ அபிஷேகாய ராமஸ்ய समारेभे बुधान्वितः कैकेयितु महीपालं मन्त्रादूषिताशया वरद्वयं पुरा दत्तं ययाचे सत्यशङ्करं वनवासाय रामस्य राज्याप्त्यै वरदस्य च तस्या वरद्वयं कृच्छम् अनुज्ञे महीपतिः रामं तदैव कैकेयी वनवासाय चादिशत् अनुज्ञाप्य कुरून् सर्वान् निर्ययौ च वनाय सह दृष्ट्वा तं निर्गतं सीता लक्ष्मणां च अनुमतुः सत्ययज्ञस्वगृहान् सर्वे भोराक्ष सत्यज्ञस्वगुर संत्यज्य गुरु स्वगुरून् सर्वे भोराक्षनयोद्धृतं पञ्जयित्वा कृशान् पौरान् निद्राणां निशिराहवः वाक्यमानं सुमन्त्रेण रथमारुह्य साकमत् सिंगिपेरपुरं गत्वा गङ्गाकुले अधराघवः गुहेन सत्कृतस्तत्र निशाम् एवम् उवाच स सारथीं सन्निमन्त्रासौ सीता लक्ष्मणसंयुतः गुहेन नीतया नावा सन्ततार च जाह्नवीं भरद्वाजमुनिं प्राप्य तं नत्वा तेन सत्कृतः राघवस्तस्य निर्देशात् चित्रकूटे वसत्सुखम् अयोध्यां तु तदो गत्वा सुमन्त्रः सोऽहविह्वलः राज्ये न्यवेदयत् सर्वं राघवस्य विशेषितं तदा कर्णय सुमन्दोक्तं राजा दुःखविमूढदिः राम रामेति विलपन् देहं युक्त्वा दिवं ययौ मन्त्रिणस्तु वसिष्ठोक्त्या देहं संरक्षय भूपतेः दूतैरानाययामासुः भरतं मादुलालयात् भरतस्तु वृतं श्रुत्वा पितरं कैगयी गिरा सकारास्य यदा विधि सहानुजः अमात्यैश्च उद्यमानोऽपि राज्याय भरतस्तदा
मनायैव ययो रामम् आनेतुं नागरैः सह स गत्वा चित्रकूटस्थं रामं चिरजटातरम् ययाचे रक्षितुं राज्यं विशिष्टात् वशिष्ठादै द्विजैः सह चतुर्दश रमाणि समानित्वा पुनरैष्याम्यहं पुरीं इत्युक्त्वा पादुके दत्त्वा तं रामः प्रत्यायापयत् गृहीत्वा पादुकेस्तस्मात् भरतो दीनमानसः नन्दिग्रामे स्थितस्ताभ्यां ररक्षस वसुन्धराम् राघवस्तु गिरेस्तस्मात् हत्वा अत्रिं समवन्दत तत्पत्नीं तु तदा सीतां भूषणैः स्वैरभूषयत् उषित्वा तु निशामेघाम् आश्रमे तस्य राघवः विवेश तण्डकारण्यं सीतालक्ष्मणसंयुतः श्रीरामो दन्दे अयोध्याकाण्डः समाप्तः। अथ आरण्यकाण्डः। व्रजन् वनेन काकुस्थो विराजं विधिचोदितं तदारमनुजम् आत्मानं हरन्तमवदित्सदा शरभङ्गाश्रमं प्राप्य स्वर्गतीं तस्य विश्यसः प्रत्यज्ञे राक्षसानां वदं मुनिभिरमुदितः तस्मात् कृत्वा सुदीक्षणं च प्रणाम्यानेन पूजितः अगस्त्याश्रमं प्राप्य तं ननाम रघुत्तमः रामाय वैष्णवं चापं केन्द्रं तूणीयुगं तदा ब्रह्मं चक्रं च गङ्गं च प्रदत्तो कुम्भसम्भवः ततः स गच्छन् काकुत्स्थः समागम्य जटायुषं वैद्येभ्यः पालनायनं श्रद्धे पितृवल्लभं ततः पञ्चवटीं प्राप्य तत्र लक्ष्मणनिर्मितां वर्णशालाम् अध्युवास तया सहितः सुखं अप्येत्येकदा रामं वव्रे शूर्पणखान् अभिकान् तन्निरक्ता लक्ष्मणं च वव्रे सोऽपि निराकरोत् राममेव ततो वव्रे कामार्थं कामसन्निभम्
पुनक्षनित्यदात्तेन सीताम् मित्रवदृशा लक्ष्मणेन ततो रामेत लक्ष्मणेन तदौ रोषात् श्रवणनासिका सा तु गत्वा जनस्थानं न वेदयत् तदा कर्णय करक्लुप्तो राघवं हन्तुमाययौ दूषणात्रिशिरो मुख्ये यादुदानय समन्वितः तत्क्षणं लक्ष्मणे सीता निधाय रघुनन्दनः करं सहानुगं संख्ये जदान लघु विक्रमः ततः शूर्पणखा गत्वा लङ्कां शोक समन्विता न्यवेदयत् रावणाय वृत्तान्तं सर्वमादितः तच्छ्रुत्वा रावणः सीतां हर्तुं कृतमादिस्तदा मारीचस्याश्रमं प्राप्य सहाये तमचोदयत् सोऽपि कर्णमृगो भूत्वा स्वर्णमृहे कृत्वा सीतायाः प्रमुखे अचरत् सा तु तं प्रहमाकृतं मृगमागर्तुं भर्तारं समयाचत नियुज्य लक्ष्मणं सीतां रक्षितुं रघुनन्दनः अन्वगच्छन् मृगं तूर्णं द्रवन्तं काननान्तरे विव्याद च मृगं रामः च निजं रूपमानितः हासीते लक्ष्मणेत्येवं रुदन् प्राणान् समत्यजत् तदा कर्णय वैदेह्या लक्ष्मणः शोधितो वृषं तत्रक्षां देवदाह प्रार्थ्य प्रययो राघवान्तिकम् तदनन्तरं समासाद्य रावणो
सीतां गृहीत्वा प्रययो गहनेन मुदान्वितः तदो जटायुरा आलोक्य नीयमानां तु जानकीं रावणं प्राप्य प्रहरत् रावणं प्राप्य रावणं प्राप्य तुण्डभक्षण कैर्मृशं चित्वैनं चन्द्रहासेन पादयित्वा च भूतले गृहीत्वा रावणः सीतां रामविशन् निजमन्दिरम् अशोकवनिकां मध्ये संस्थाप्य जनकात्मजां रावणो रक्षितुं तेनां नियोजनिशाचरैः हत्वा रामस्य मारीचम् आगच्छन् अनुजैरितां वार्ताम् आकर्ण्य दुःखार्तिः पर्णशालाम् उपागमत् अतृष्टा तत्र वैदेही विचिन्वानोतवनान्तरे सहानुजो ग्रसराज्यं छिन्नपक्षं तदर्शसः तेनोक्तं जानकी वार्तं श्रुत्वा पक्षामृतं शतं त्यक्त्वा सहानुजो रामः चक्रे दस्योदकक्रियाम् आत्मनो अभिभवं पश्चात् कुर्वती पतिलक्ष्मणः अयोमुखीं सहाराशु अयोमुखीं सहाराशु सुप्तश्रवणनासिकाम् ग्रहीतोतौ कबन्तेन भुजौ तस्य कृत्रतां ततस्तु याचितौ तेन तद्देहं देहदृशातौ सा तु दिव्या कृति भूत्वा रामं सीतो उपलब्धये सुग्रीव पृष्यमुखस्थं याकित्युत्वा दिवं ययौ ततः प्रीतो रघुश्रेष्ठः सपर्याश्रमम् अभ्ययात दया अभिपूजित पक्षात् प्राप स लक्ष्मणः इति श्रीरामो तन्ते पंपां प्राप स लक्ष्मणः इति श्रीरामो तन्ते आरण्यकाण्डः समाप्तः। अथ किष्किन्धाकाण्डः हनुमानत सुग्रीव निर्दिष्टो रामलक्ष्मणौ प्राप्य श्रुत्वा तु वृत्तान्तं तेन तौ समयोजयत् ततो रामस्य वृत्तान्तं सुग्रीवाय निवेद्य सः सख्यं च
सख्यं च कारयामास तयोः पावगसन्नितौ प्रतिज्ञे तदा रामो तदा रामो हनिष्यामीति बालिनं तर्शयिष्यामि वैदेहीम् इत्यन्येन च संश्रुतं सुग्रीवेण अत रामाय भ्रातृवैरस्य कारणं निवेदितमशेषं च बलाधिक्यं च तस्य तत्क्षणं दुन्दुभेहैः सा कायं सुग्रीवेन प्रदर्शितं सुदूरं प्रेषयामास पुष्पादाङ्कुष्ठेन राघवः पुनक्ष दर्शिदांस्तेन सालान् सब्दरभुक्तमः बाणेनैकेन चित्सेद सार्धं तस्यानुशङ्कया किष्किन्धां प्राप्य सुग्रीवः ततो रामसमन्वितः जहर्षातीव संहृष्टः कोपयन् वानराधिपं वाली निष्कम्य सुग्रीवं समरे अपीडयत्पृशं सोऽपि संभग्न सर्वाङ्गः भ्रातृवत् राघवान्तिकम् कृतशिघ्नस्तु रामेण पुनरेव च वालिनं रणायाह्वयत् क्षिप्रम् तस्थौ रामस्तिरोहितः क्षेममाली तदो वाली तारया अभिहितं हितं निरस्य कृपितो भ्रात्रा रणं चक्रे सुदारुणम् बाणेन वालिनं रामो भूमो नयपादयत् सोऽभिराम इति ज्ञात्वा देहं त्यक्त्वा दिवं ययौ साक्षात् सबन्तं सुग्रीवं समाश्वास्य
रघुत्तमः वानराणामधिपतिं सखारश्रितवत्सलः ततो माल्यवतः पृष्ठे रामो लक्ष्मणसंयुतः उवाच चतुरो मासान् सीता विरहदुःखितः अद रामस्य निर्देशात् लक्ष्मणो वानरातिपम् आनयत् प्लवङ्कैः साकम् हनुमत्मृगैर्गिरं सुग्रीवो राघवं दृष्टवचनात् तस्य वानरान् सीतामन्वेष्टुम् अशासु आशासु सदसृष्वपि ततो हनुमतः बाणो ततो रामो अङ्गुलीयकं विश्वासाय तु वैद्याः तत् गृहीत्वा च निर्ययो ततो हनुमत् प्रमुखाः वानरातु दक्षिणं दिशं गत्वा सीतां विचिन्वन्तः पर्वतं विन्ध्यमाप्नुवत् समयातिक्रमात् तत्र चक्रुः प्राययोपवेशनं ते अत्र सम्पातिना प्रोक्तां सीता वार्तां च शुश्रुषुः ततः प्राप्नुवन्तम् अङ्गदाभ्यासप्लवङ्कमाह तं विलङ्कितुं तेषां कक्षित अभवत् श्रमः स्वप्रभावदृशं शाभिः तदा जाम्बवन्तम् उत्सुभिः संवर्धितो महीन्द्रादिम् आरुरोह अनिलात्मजः श्रीरामचन्द्रे किष्किन्धा काण्डः समाप्तः। अदीदरकाण्डः अभिवाद्यात् सकलान् अमरान् पवनात्मजः उप्लुवेश गिरे तस्मात् विलङ्घयितुमर्णवम् स समुलङ्क्य मैनाकं सुरसाम् अभिवाद्य च निहत्य सिंहिकां नित्या पारं प्राप महोददेह लङ्कादिदेवतां जित्वा तां प्रविश्य अनिलात्मजः सीतां विचिन्वनन् अत्राक्षित् निद्रानं निशिरावनम् अपश्यंस्तत्र वैदेहीं विचिन्वाणस्तदस्ततः अशोकवनिकां गत्वा सीतां खिन्नां तदर्शसः पादपं कञ्चिदारुह्य तत्फलाशैः सुसंवृतः आस्ते स्म मारुतिस्तत्र सीतेयं इति तर्कयन् रावणस्तु तदा अप्येत्य मैथिलीं मदनार्तिदः
भार्या भवममेत्येवं बहुधा समयाचत अहं त्वदनुगान श्यामित्येषा तं निराकरोत् काममन्युपरीतात्मा रावणो अथ गृहं ययौ हते तु रावणे सीतां प्रलपन्तीं च मारुतिः उक्त्वा रामस्य वृत्तान्तं प्रददो चाङ्गुलीयकम् तत्समादाय वैदेहीं विलप्य च पृशं पुनः चूडामणिं तदो तस्य करे सा मारुदेहि प्रियम् मा विषादं कृता देवी राघवो रावणं रणे हत्वा त्वां नेष्यदित्येनाम् ஆஸ்வாஸ்யச்ச விநிர்யயோ. ஃபுல்லா பாடி இது படிச்சிடலாமா? படிக்கலாம். நீதிமான் சோ அபி சஞ்சிந்த்ய பவஞ்சோபவனம் ச தத் அக்ஷாதினி ச ரக்ஷாம்சி பகுனி சமரே அவதித் ததஹ சக்ரஜிதாயுக்தே பக்தஹ பவனநந்தனஹ प्रतापं रघुनाथस्य रावणाय न्यवेतयत् रक्षादिपीदलाङ्गुलः सतो लङ्कामशेषतः दत्त्वा सागरमुत्तीर्य वानरान् समुभागमत् स गत्वा वानरैः साकं राघवायात्मना कृतं निवेदयित्वा सकलं तदो चूडामणिं च तम्. इति श्रीरामोदन्दे सुन्दरकाण्डः समाप्तः. 5 minutes இருக்கு. யுத்தகாண்டம் ஆரம்பிக்கலாமா? என்ன பண்ணலாம் மேடம்? படிச்சிடலாமா சுந்தரகாண்டம்? திருப்பி நான் ஒரு தடவை சுந்தரகாண்டத்தை படிச்சு முடிச்சிடலாமா? ஓகே. அத சுந்தரகாண்டக அபிவாத்யாத சகலான் அமரான் பவனாத்மஜக புப்ளுவேசகிரேஸ்தஸ்மாத் விலங்கயுதுமர்ணவம் சசமுலங்க்ய மைனாகம் சுரசாம் அபிவாத்ய ச நிகத்ய சிம்ஹிகாம் நித்யா பாரம் பிராபமகோததேஹீம் लङ्कादिदेवतां चित्वा तां प्रविश्यानिलात्मजः सीतां विचिन्वन् अद्राक्षेत् निद्राणं निशि रावणम् अवश्यं तत्र वैदेही विचिन्वास्ततस्ततः अशोकवनिकां गत्वा सीतां खिन्नां ददर्शसः पाशपं कञ्जितारोह्य तत्पलाशेषु संवृतः आस्ते स्म मारुतिस्तत्र सीतेयमिति तर्कयन् रावणस्तु तदाभ्येत्य मैथिलीं मदनार्तितः भार्या भव ममेत्येवं बहुधा समयाचत अहं त्वत् अनुहानस्याम् इत्येषातं निराकरोत् काममन्युपरीतात्मा रावणौ अथ गृहं ययौ कथे तु रावणे सीतां प्रलपन्तीं च मारुतिः उक्त्वा रामस्य वृत्तान्तं प्रददो च अङ्कुलीयकम् तत्समादाय वैदेही विलप्य सपृशं पुनः चूडामणिं तदो तस्य करे सा मारुतिप्रियं मा विषादं कृता देवी राघवो रावणं रणे हत्वा त्वं निश्यत्येनाम् आश्वास्य स्वविनर्ययो नीतिमांसो अपि सञ्जिन्त्य भवञ्चोपवनं च तत् रक्षादीनि स रक्षांसि बहूनि समरे वसेत्
शतसक्रजितायुक्ते बद्धः पवननन्दनः प्रतापं रघुनाथस्य रावणाय न वेदयत् रक्षोदीपितलाङ्कूलः सातु लङ्कामशेषतः त्यक्त्वा सागरमुत्तीर्य वानरान् समुपागमत् स गत्वा वानरैश्चापं राघवायात्मना कृतं निवेदयित्वा सकलं ततो चूडामणिं शतं श्रीरामो तन्ते सुन्दरकाण्डः समाप्तः வெரி குட் நல்லா படிச்சுட்டு முடிச்சிடலாமா இப்போ முடிச்சிடலாம் மேடம் எல்லாம் வந்து தானே பண்ணிருக்கலாம் கிராமர் மேடம் நான் தேர்ஸ்டே நான் லீவ் ஓகேம்மா டியூஸ்டே வருவேன் வேற யாரும் வருதுல்ல சார் வருவார் இவங்களும் வருவாங்க விஜயமங்கலமும் வருவாங்க நீங்க கிராமர் ஸ்டார்ட் பண்ணுங்க நான் பாத்துக்கிறேன் ஓகே ஓகே 2 பேரும் இருந்தா கூட பரவாயில்ல நம்ம நடத்திடலாம் சரிங்க நானும் வந்து வரலனாக்க மெசேஜ் அனுப்பிடுறேன் சரிங்க स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ता सुखिनो भवन्तु लोकाः समस्ता सुखिनो भवन्तु थैंक यू मैडम थैंक यू मैडम थैंक यू